कल्याण वेंकटेश्वर स्वामिन् सीताराम लक्ष्मण भरत शत्रुघ्न हनुमत परिवार समेत रामचंद्र परब्रह्मणे नमः। तव कल्याण महोत्सवांगत्वेन चतुर्वेद पारायणाम् अवधारयां तेषां प्रथमतः अर्ग्वेद प्रिया अर्ग्वेदमवधारय। ओम अर्तंज सत्यं गाभेत्तपसोऽध्यजायथ ततो रात्रयजायत ततः समुद्रोर्णवः समुद्रादर्णवादधि संवत्सरो अजायथ अहोरात्राणि विदधद्विश्वस्य विशतो वशि सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयतु दिवं च पृथिवीं चान्तरिक्षमथो स्वः स्वस्ति। यजुर्वेद श्रवणार्थं यजुर्वेद प्रिया यजुर्वेदमवधारय। ओम विष्णोर्वाडमसि विष्णोः पृष्ठमसि विष्णोश्चक्रे स्थो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। यजुर्वेद श्रवणार्थं सामवेद प्रिया सामवेदमवधारय। ओम तत्त्वोगाय सुते सचा पुरुहूताय सत्वने संयज्ञावेनाशाकिने यस्ते नूनं शतक्रकाविन्द्रद्युम्निता मोमदः तेना नूनं मदे मदेः गाव उपमदा वाटे माही यज्ञस्यारप्सुदा उभाकर्णा हिरण्यया। स्वस्ति सामवेदश्रवणां प्रणधर्वेद प्रिया अधर्वेदमवधारय। ओम शन्नो देवीरभिष्टजा आपो भवन्तु पेतये संयोरभिस्रवन्तु नः। चतुर्वेद श्रवणार्थं उपनिषद्वाक्य प्रिया उपनिषद्वाक्यमवधारय। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। वेदमनोच्याचार्योऽन्तेवासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुं मा व्यवच्छेत्सीः। सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। यान्यनवत्यानि कर्माणि तानि सेवितव्यानि नोनितराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नोनितराणि। ये चास्मच्छ्रेयांसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यं। श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् धिया देयम् संविदा देयम्। अथ यदि ते कर्म विचिकित्सा वा वृतविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः संवर्षिणः युक्ता आयुक्ताः अलूक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः। तथाख्यातेषु ये तत्र ब्राह्मणाः संवर्षिणः युक्ता आयुक्ताः अलूक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः। एष आदेशः एष उपदेशः एषा वेदोपनिषदु एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम्। शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुग्रवः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् अतमवादिशं सत्यमवादिशं तन्मामावीतु तद्वक्तारमावीतु आवीर्माम् आवीद्वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। उपनिषद्वाक्यश्रवणान्तरो षडङ्गादिसप्तसहस्रानवधारय। ओम पूर्वं रामतपोवनानि गमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं
तस्य द्राविडकुम्भकर्णनिधनम् एतद्भिरामायणं धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः नामकाः पाण्डवास्तीव यमकुर्वत सञ्जया इच्छामोहि महाबाहो मृगवीरं महाबलं विजयेन महतायान्तं रामं छत्रावृताननं तं दृष्ट्वा शत्रुहन्तारं महर्षीणां सुखावहं बभूव हृष्टा वैदेही भर्तारं परिषस्वजे तासामाविरभूच्छौरिः स्वयमानमुखाम्बजिः पीताम्बरधरस्रग्वी साक्षान्मन्मथमन्मथ यो भूतचरणं निखिलान्तरात्मा शास्तारमापचरचिन्त्य गुणैरुदारः नारायणः परमपदं सविहाय भूमौ श्रीरामतीर्थकुतरे वसते पुरारिः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामि पुष्करणीतीरे रमया सह मोदते चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम् त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदात्ताय मङ्गलम् सौमित्रिणाय जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम् दण्डकारण्यवासाय खण्डितामरशत्रवे वृद्धराजाय भक्ताय मुक्तिदायास्तु मङ्गलम् सादरं शबरीदत्तफलमूलाभिलाषिणे सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलम् हनुमत्समवेदाय हरीशाभीष्टदायिने वालिप्रमथनायास्तु महाधीराय मङ्गलम् श्रीमते रघुवीराय सेतोल्लङ्घनसिन्धवे जितराक्षसराजाय राधीराय मङ्गलम् आसाद्यनगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैर्वदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कुलाय स्वमङ्गलम् वेदात्मकप्रमाणेन सात्विकैश्च प्रमातृभिः प्रमेयेण सह श्रीमान् वर्धतां यतिशेखरः सर्वे जना